अहमस्मि रिपुः। अहम् अस्मि सिम्पल्। अत्र उपस्थितः सर्वे आचार्याः तथा समस्त छात्रगणः समेषां हार्दिकं स्वागतम् अभिनन्दनं च। इयं प्रस्तुतिवेला। कालिदास महाकवि कालिदास शाकुन्तलं स्वस्य शाकुन्तलं ग्रन्थमध्ये उक्तम् अपरितोषाद् विदुषां न साधु मन्ये प्रयोग विज्ञानम्। या अर्थात् यावत् प्रस्तुति न भवति, यावत् काले यावत् पर्यन्तं प्रस्तुति न भवति तावत् पर्यन्तं मनसि संशयं जातं। किं संशयं जातं कि अहमपि पूर्णं भवेत् न भवेत्, एतदर्थं संशयं जातम्। अथ उपरान्तम् आदौ सरस्वती वन्दना। या ब्रह्माच्युत शंकर प्रभृतिर्देवै सदा वन्दिता क्षमां पातु सरस्वती भगवती निःशेषजाड्यापा। तथा वयम् अत्र नालन्दा विश्वविद्यालये संस्कृत सम्भाषण सत्रे अस्मिन् सत्रे प्रमाणपत्रं पाठ्यक्रमं किं किम् अस्ति अत्र एकवारम् अग्रिम स्लाइड् मध्ये वयं पश्यामः। विषय अनुक्रमणिकः। अस्मिन् दिने अद्य दिने कः जातं किं जातम् अत्र सद्व्यवहारः संस्कृतं संस्कृत समाचारपत्राणि अग्रे स्लाइड् मध्ये वयं पश्यामः। तर्हि प्रतिदिवसे संस्कृत समाचारपत्राणि कति जना पठन्ति इति अगले स्लाइड मध्ये संस्कृत रोजगारस्य अवसरः कुत्र स्यात् अग्रिमे पश्यामः वयं। तदैव वयं किम् अधीतवन्तः अस्मिन् सत्रे किं वयं पठितवान् आसन्। तदुपरान्तं वयं अस्माकं प्रस्तुति भवतां समक्षे अपि अस्ति। तथा प्रस्तुति उपरान्तम् अतिथि वक्तव्यम् अस्ति। तथा धन्यवाद समर्पणं सद्भावना अन्तिमे सद्भावना मन्त्रम्। एतत् चित्रं गतवर्षस्य वर्तते। अस्मिन् चित्रे प्रमाणपत्रं दीयते। तथा 21 शताब्द्यां मध्ये का उपादेयातः संस्कृतभाषायाः। तथा अत्र एतत् स्लाइड् मध्ये अस्ति काकः अस्माकं देशे कति संस्कृत विश्वविद्यालयाः सन्ति, कति पाठशालां सन्ति वर्तमान समये। तथा अग्रिमः कति संस्कृतवक्तारः अस्माकं भारतवर्षे इदानीं कति संख्या अस्ति यः संस्कृतभाषा वदन्ति जनाः। तथा अत्र प्रतिदिवसे कति संस्कृत समाचारपत्राणि विक्रयणं भवति अत्र दीयन्ते। संस्कृत साहित्यं किम् अस्ति, कथमति संस्कृत साहित्य मध्ये किं स्यात्, तर्हि द्वौ शाखा अस्ति वैदिक तथा लौकिक। तथा ऋग्वेदापि दीयते। वेदाङ्गः कति वेदाङ्गः अत्रापि अत्र स्लाइड् मध्ये अस्ति। तथा लौकिक साहित्य मध्ये के महाभारत रामायण इत्यादि पुराण इत्यादि सन्ति। तत्र विविध शास्त्राणि यानी वैज्ञानिक साहित्य मध्ये के सन्ति। तत्र म्यूजिक मध्ये वयं पश्यामः सामवेद इत्यादि, तथा प्रोसोडी छन्दशास्त्रम् इत्यादि, तथा ग्रामर इत्यादि वयं पश्यामः। तदुपरान्तं भारतवर्षे दर्शनशास्त्राणि बहूनि दर्शनशास्त्राणि परञ्च द्वौ भागौ स्तः। प्रथमं तु आस्तिकदर्शनं यः षड्दर्शनं स्यात्, तथा तदुपरान्ते नास्तिकदर्शनं यः त्रयदर्शनमपि अस्ति। तथा आधुनिके संस्कृतसाहित्यस्य किम् उपादेयता भवति, तथा संस्कृतस्य अध्ययनस्य का उपादेयता भवति अग्रे वयं पश्यामः। अत्र दीयते यः ब्रिटिश शासनकाल मध्ये अस्माकं भारतस्य अनुवादपद्धतिः जातम् अनुवादपद्धतिः भवति। तर्हि विश्वे अस्वीकृता एषा पद्धति इति पश्यामः। विश्वे एषा पद्धति अस्वीकृता भवति। परञ्च दौर्भाग्यं
सम्प्रति भारते विश्वे संस्कृतविषये पाठ्यते न तु संस्कृतं, केवलं संस्कृतविषये पाठ्यते, केवलं संस्कृतं विषये न जानन्ति, एतत्तु दुर्भाग्यमस्ति। भारतसर्वकारस्य संस्कृतस्य प्रति लक्ष्यं किं किम् अस्ति अत्र दीयन्ते। प्रथमं तु संस्कृतज्ञानविज्ञानस्य भाषा भवेत्, पुराणम् इत्येव न भवेत्, न साधुं सर्वम्। तर्हि 10 वर्षाणि यावत् कानि कानि के लक्ष्यानि सन्ति भारतसर्वकारस्य अत्र। समस्त भारते संस्कृतः सर्वत्र व्यवहारः भाषा स्यात्, व्यवहार की भाषा स्यात्। आधुनिक विषय सह संस्कृतस्य अध्यापनं स्यात्। नूतन विषयाणां शोधं नवीन विषयाणां शोधं भवेत् इति, तथा ज्ञाननिधि परिपोषणं स्यात्। तथा अग्रिमे वयं पश्यामः संस्कृत मध्ये कुत्र कुत्र रोजगारं वर्तते। तत्र भारतवर्षे बहूनि संस्थानानि सन्ति यत्र रोजगारः, संस्कृत विषये रोजगारः सन्ति। अत्र स्लाइड मध्ये दत्तमासीत्, NIT मध्ये बहूनि संस्थानि अस्ति, BEd DEd इत्यादीनि। तथा वर्तमाने अस्माकं भारतदेशे अष्टादशी परियोजना अपि चलितुं शक्नोति। तथा अन्य रोजगार योजना किम् IAS मध्ये, PCS मध्ये तथा संस्कृत शिक्षकः मध्ये रोजगार अवसरः अस्ति। अधुना वयं पश्यामः, गत मासे वयं यावत् वयं अत्र संस्कृतसत्रे संस्कृत विभागे वयं आगतवान्, प्रवेशं स्वीकृतवान्, तत्रतः अद्य पर्यन्तं किं किम् अधीतवन्तः वयम् अत्र पश्यामः। लिपिज्ञानं च इति अध्ययनं जाता, संस्कृत साहित्यस्य इतिहासस्य अध्ययनं जाता, तथा वर्णपरिभाषा शब्दावली इत्यादीनां ज्ञानं भवेत्। उपसर्ग प्रत्ययसर्ग च इत्यस्य ज्ञानं भवेत्। तथा धातुपरिचयः स्यात्, कथं धातुपरिचयः, धातुः किम् अस्ति, तस्य रूपं कति अस्ति इत्यादि परिचयः। तथा व्याकरणविषयः, गद्यपद्य पठनं स्यात्, कथं गद्य पठनीय, पद्यं कथं पठनीयम्, उच्चारणं कथं क्रियते, लेखनं कथं क्रियते, संस्कृत मध्ये संभाषणं कथं भवेत्। तथा संगणकस्य मध्ये संगणकस्य प्रयोगः कथं स्यात् अस्माकं संस्कृतजगतः। रोजगार विमर्श, श्लोकोच्चारणं कथं भवेत्, शुद्धदृष्ट्या आवेदनपत्रलेखनम् इत्यादिना बहवः संस्कृतविषये पठितवान् भवन्तः सर्वे। तथा अधुना प्रस्तुतिः भवतां समक्षे। प्रथमं श्री शिवेन्द्र नारायण शर्मणः अत्र आगत्य स्वकीय प्रस्तुति प्रस्तौति। वेरी गुड। अद्य स्वपरिचय तथा दिनचर्या वदामि। मम नाम शिवेन्द्र नारायण शर्मा अस्ति आसीत्। मम प्रारंभिक शिक्षा ग्रामीण परिवेशे अभूवन्। तत्पश्चात् माध्यमिक परीक्षायां बिहार शरीफ नगरस्य आदर्श उच्च विद्यालय प्राप्तवान्। तत्पश्चात् उच्च शिक्षा प्राप्त्यर्थम् अहं पाटलिपुत्र गतवान्। शिक्षकः अस्मि। अहं प्रातः 5 उत्तिष्ठामि। नित्यक्रियाविधिं निवृत्य सामान्य 7 समाचारपत्रस्य पठामि। सामान्य ईश्वरस्य ध्यानम् उपरांत 9 अहं भोजनं करोमि। तत्पश्चात् विद्यालयं गच्छामि। विद्यालये गत्वा
विभिन्नेषु कक्षासु अहं पाठयामि। सार्ध 1 अहम् अल्पाहारं करोमि। 4 पर्यन्त विद्यालयस्य कार्यं करोमि। तत्पश्चात् वर्तमान समये सायंकालीन सत्रे नालंदा विश्वविद्यालये पठामि। धन्यवाद। मानवहिताय सद्गुरु कबीर जीवनम् अस्ति। अहं भारतदेशे बिहारराज्यस्य नालन्दा जनपदस्य राजगीरनगरे निवसामि। सद्गुरु कबीरः भारतदेशे उत्तरप्रदेशराज्यस्य वाराणसी जनपदस्य लहरतारा तडागे प्रकटो अभवत्। सद्गुरु कबीरः गुरोः नाम श्रीरामानन्दाचार्यः आसीत्। नीरू नीमा दंपती पालनं कृतवान्। सद्गुरु कबीरः बीजग्रन्थ प्रणेता आसीत्। एषः परम रहस्य ज्ञानमय ग्रन्थः आसीत्। सद्गुरु कबीरः मानवहिताय उद्यतः भवति। सद्गुरु कबीरः मानवहिताय उद्यतः भवति। सत्यभाषणं सदाचरणं तस्य जीवनादर्शनम् आसीत्। सत्ये अहिंसा तस्य दृढविश्वासः आसीत्। सद्गुरु कबीरः धर्मनिरपेक्ष सन्तः आसीत्। सद्गुरु कबीरः कथयितुं सर्वे जनाः एकः परमात्मा सन्तानः आसीत्। एकः परमात्मा सन्तानः आसीत्। जाति धर्म विवादः व्यर्थः आसीत्। सद्गुरु कबीरः साख्यां शब्दः मानव बहवः उपयोगी सन्ति। संगीतमय साखियां मानव हृदयस्थ गुंजयति। सद्गुरु कबीरः एकः प्रधान संस्था लहरतारा वाराणसी मध्ये अस्ति। अस्य शाखा राजगीर मध्ये अस्ति। तत्र अहं निवसामि। तस्य साखी मानुष जन्म दुर्लभ है, देह न बारंबार, तरवर जो पत्ता झड़े बहुरी न लागे डार। बोली तो अनमोल है जो कोई बोले जान, ये तराजू तौल के तबमुख बाहर आन। कंद मूल फल अन्न यह नरहित भोजन जान, मद्य मांस राक्षस ये तुमत खास जान। आए हैं सो जाएंगे राजा रंग फकीर, एक सिंहासन चढ़ चले एक बांधे जात जंजीर। धन्यवाद। मम नाम सुबोध कुमार अस्ति। मम पितुः नाम बालेश्वर प्रसाद यादव अस्ति। मम मातुः नाम चिन्ता देवी अस्ति। अहं भारतदेशस्य बिहारराज्यस्य नालन्दा जनपदस्य राजगीरे नगरे निवसामि। अहं नालन्दा विश्वविद्यालये पठामि। अत्र अहं संस्कृतभाषा पठामि। अहम् एकः गणितविषयस्य शिक्षकः अस्मि। मम प्रस्तुत विषय त्रिकोणमिति शिक्षणम् अस्ति। भारतीय ज्ञान विज्ञान गणितं भवति। संख्यालिपि विकासे अभवत्। शून्य आविष्कारे आर्धक कृतवान्। त्रिकोणमिति शब्दस्य अर्थः त्रय कोण मापनं भवति।
त्रिकोणमिति अतस्या षट्शाखा भवति साइन थीटा इत्यस्य पूर्वनाम साइन भवति इत्यस्य समतुला भवति इत्यस्य अभिप्राय भवति जया cos थीटा इत्यस्य पूर्वनाम कोसाइन भवति इत्यस्य अभिप्राय कोज्या tan थीटा इत्यस्य पूर्वनाम टैजेंट भवति इत्यस्य अभिप्राय स्पर्श cot थीटा इत्यस्य पूर्वनाम कोटैजेंट इत्यस्य अभिप्राय प्रतिलोम स्पर्श sec थीटा इत्यस्य पूर्वनाम सेकेंड इत्यस्य अभिप्राय प्रतिलोम कोज्या भवति cosec थीटा इत्यस्य पूर्वनाम cosine इत्यस्य अभिप्राय प्रतिलोम जया sin थीटा विपरीते cosec थीटा cos थीटा विपरीते sec थीटा tan थीटा विपरीते cot थीटा sin थीटा समतुले भवति लंब विभाजन कर्णस्य समतुले अर्थ अभिप्राय इक्वल लंब विभाजन कर्णस्य अभिप्राय लंब बटा गर्भ cos थीटा समतुले भवति आधार विभाजन कर्णस्य tan थीटा समतुले भवति लंब विभाजन आधारस्य cot थीटा समतुले भवति आधार विभाजन लंबस्य sec थीटा समतुले भवति कर्ण विभाजन आधारस्य cosec थीटा समतुले भवति कर्ण विभाजन लंबस्य sin थीटा गुणनफले cosec थीटा समतुले भवति एकस्य sin थीटा समतुले भवति एकम विभाजने cosec थीटा cosec थीटा समतुले भवति एकम विभाजन sin थीटा tan थीटा गुणनफले cot थीटा समतुले भवति एकस्य tan थीटा समतुले भवति एकम विभाजन cot थीटा समतुले भवति एकम विभाजन tan थीटा sec थीटा गुणनफले cos थीटा समतुले भवति एकम sec थीटा समतुले भवति एकम विभाजन cos थीटा समतुले भवति एकम विभाजन sec थीटा sin स्क्वायर थीटा योगफले cos स्क्वायर थीटा समतुले भवति एकम अधुना वयम् अस्माकं समक्षे विनीता कुमारी आगत्य स्वकीयप्रस्तुतिं प्रस्तौति। अत्र आगत्य शिक्षिका वसखा मम नमस्कारः स्वीकरोतु। शिक्षिका एव गुरु ब्रह्मा गुरु विष्णु गुरुदेवो
महेश्वरा गुरु साक्षात् ब्रह्मा तस्मै श्री गुरुवे नमः। अहम् अस्मि विनीता। मम जन्म भारतदेशस्य बिहारराज्यस्य नालन्दा जनपदस्य राजगीर प्रमण्डल अन्तर्गते कटारी नामक ग्राम अभवत्। मम प्रस्तुति विषय रम्यं राजगीर नगरम्। इतश्चित्रं राजगीर पर्वताः सन्ति। राजगीर पञ्चपर्वताः सन्ति। मध्ये राजगीर स्थिता। एतत् स्थाने बहवानि पर्यटनं क्षेत्रम् अस्ति। अस्मिन् स्थाने अनेकानि कुण्ड सन्ति। ब्रह्मपुत्रीकुण्ड, सप्तधरकुण्ड, गंगा यमुना कुण्ड, अनेकानि कुण्ड सन्ति। राजगीर नगरे सर्वधर्म संगमः सन्ति। हिन्दू जैन बौद्ध अनेकानि धर्माः सन्ति। एतत् चित्रं जरादेवी मन्दिरम् अस्ति। एतत् चित्रं सप्तधरा अस्ति। एतत् चित्रं वेणुवन अस्ति। वेणुवन बौद्धधर्म आश्रय अस्ति। अस्मिन् स्थाने पर्यटनं स्थलम् अस्ति। यत्र स्थाने देश विदेश अनेकानि जनाः आगताः एव दर्शनं करोमि। एतत् चित्रं मेला अस्ति। राजगीर प्रति 3 वर्ष कुम्भमेला आयोजना भवति। कुम्भमेला सर्वप्रमुख अस्ति। कुण्ड स्नान कृत्वा जनाः पुण्यकामना कुर्वन्ति। एतत् चित्रं पाण्डुपोखर अस्ति। एतत् चित्रं पाण्डुमहाराज्ञा अस्ति। पाण्डुमहाराज्ञा पाण्डुपोखर मध्ये स्थापिता अस्ति। पाण्डुपोखर अनेकानि भ्रमणं स्थलं सन्ति। एतत् स्थाने अनेकानि जनाः आगताः अर्थात् भ्रमणं कृतवती। एतत् स्थाने बालाः यौवनाः अनेकानि क्रीडा सामग्री अस्ति। एतत् चित्रं स्वर्णभण्डार अस्ति। एतत् स्थानं पूर्वसाम्राज्ये धनं सञ्चय करोमि। एतत् चित्रं नौलक्खा मन्दिरम् अस्ति। अस्मिन् स्थाने बौद्धधर्मस्य नाम विख्याता अस्ति। इतस्तः स्थानम् अनेकानि जनाः आगताः एवं बौद्धदर्शनं कृतवान्। एतत् चित्रं जैनधर्मपि स्थलम् अस्ति। अनेकानि जनाः श्रद्धापूर्वकम् आगताः। एतत् चित्रं घोडकटूर अस्ति। अस्मिन् स्थाने पर्यटनं स्थलम् अस्ति। एतत् स्थाने एक बौद्ध विशाल प्रतिमा स्थापिता अस्ति। एतत् स्थाने एकः बृहत् तडागः अस्ति। तडागः अनेक जलक्रीडा सामग्री अस्ति। अनेक जनाः आगताः क्रीडा कृतवन्तः। एतत् चित्रं विश्वशान्ति स्तूपः अस्ति। विश्वशान्ति स्तूपः भव्य मन्दिरम् अस्ति। अनेकानि जनाः आगताः एवं बौद्ध भगवान् दर्शनं कृतवत्। शान्तिस्तूपात् प्राप्ते तु द्विमार्गः अस्ति।
एकः रज्जुमार्गः अस्ति, द्वितीय गिरिमार्गः अस्ति। एतत् चित्रं विश्वविद्यालय आगतः। विश्वविद्यालय सर्वत्र विश्वजना आगतः शिक्षा प्राप्तुं कृतवत्। अहं सौभाग्य अस्मि एतत् स्थाने संस्कृतभाषायां शिक्षा प्राप्तुं कृतवती। इदं श्लोकः एकः ज्ञानं प्रति वदति। न चौर्यहारे न राज्यहारे न च भार्यकारी न भ्रातृभाज्यं व्यय कृते वर्धता एतं धनं सर्वधनं प्रधानम्। अतं धन्यवादः। अग्रिमः अस्ति सिम्पल् कुमारिः। अत्र उपस्थिताः सर्वे जनाः मम नमस्कारः। मम नाम सिम्पल कुमारी अस्ति। मम जन्म जनवरी मासस्य प्रथमा तिथौ 97-19 वर्षे अभवत्। अहं भारतस्य बिहार राज्यस्य नालन्दा जनपदस्य राजगीर नगरे निवसामि। वर्तमान समये संस्कृतस्य अतीव महत्त्वम् अस्ति। अतः अहं संस्कृत ज्ञान प्राप्त कर्तुं नालन्दा विश्वविद्यालये पठनार्थम् आगच्छामि। मम प्रस्तुति विषयः अस्माकं पर्वाणि इति अस्ति। अस्माकं भारतदेशः एकः धर्मनिरपेक्षः देशः अस्ति। अत्र विविध जात्य धर्म सम्प्रदायानां जनाः निवसन्ति। सर्वधर्मणः जनानां स्वकीय एकं सांस्कृतिक विरासता अस्ति, यत् पृथक् पृथक् पर्वाणि माध्यमेन प्रतिभवति। किन्तु किञ्चित् पर्व अस्ति यथा यस्य आराष्ट्रे मन्यन्ते। एतादृश पर्व राष्ट्रीय पर्व कथ्यते। यथा हि स्वतन्त्रता दिवसः। अस्माकं देशे स्वतन्त्रता दिवसः अस्माकं देशे अगस्त मासस्य 15 तिथौ 1749 वर्षे स्वतन्त्रता अभवत्। अस्मिन् दिवसे दिल्ली स्थित लाल किला मध्ये अस्माकं देशस्य राष्ट्रपति ध्वजोत्तोलनं करोति। अपरः उत्सवः अस्ति गणतन्त्रदिवसः। अस्माकं देशे 15 तिथौ 15-19 वर्षे गणतन्त्र स्थापिता अभवत्। अस्मिन् दिवसे अपि लाल किला मध्ये ध्वजोत्तोलनं करोति। अपरः उत्सवः अस्ति गान्धी जयन्ती। अक्टोबर मासस्य 2 तिथौ अहिंसायाः पूजितः महात्मा गान्धी महोदय जन्म अभवत्। इत्थम् अस्माभिः राष्ट्रीय पर्व मन्यन्ते। अस्माकं देशे आवर्षं राष्ट्रीय पर्वाणि मन्यन्ते। यथा हि दीपावली पर्व कार्तिक मासे अमावास्या तिथौ भवति। अस्मिन् दिवसे सर्वे जनाः स्वगृहाणि स्वच्छानि कृत्वा च सुसज्जितं करोति। अपरः उत्सवः अस्ति होलिकोत्सवः। होलिकोत्सव पर्व अस्माकं देशे फाल्गुन मासे पूर्णिमायां तिथौ भवति। अस्मिन् दिवसे सर्वे जनाः स्वकीय भेदभाव विस्मृत्य परस्परम् अबीर गुलाल लेपनं कुर्वन्ति। अपरः उत्सवः अस्ति विजयादशमी। आश्विन मासे दशम्यां तिथौ भवति। अस्मिन् दिवसे माता दुर्गायाः नवमरूपायाः पूज्यन्ते च सत्यस्य विजया अभवत्। अपरः उत्सवः अस्ति जन्माष्टमी उत्सवः भाद्रपद मासे अष्टमी तिथौ भवति। अस्मिन् दिवसे ईश्वरस्य श्रीकृष्णस्य जन्म मथुरायाम् अभवत्। अयम् उत्सवः मथुरायाम् अतीव उत्साहे च मन्यन्ते। अपरः उत्सवः अस्ति
अपरा उत्सवः अस्ति रक्षाबन्धन। रक्षाबन्धन श्रावण मासे पूर्णिमायां तिथौ भवति। अस्मिन् दिवसे भगिनी स्वभ्रातुः हस्तेन रक्षाबन्धनं कुर्वन्ति। अस्मिन् अपरा उत्सवे अस्ति गणेश चतुर्थी। गणेश चतुर्थी भारते अनेका भागे मन्यन्ते, किन्तु अयम् उत्सवः महाराष्ट्रायाम् अतीव उत्साहेन मन्यन्ते। अपरा उत्सवः अस्ति ओणम्। ओणम् अस्माकं दक्षिण भारतस्य केरल राज्ये अतीव उत्साहेन मन्यन्ते इति हिन्दुजनाः अयं सर्वे उत्सवः अतीव उत्साहेन मन्यन्ते। अस्माकं भारतदेशे कदाचित् मुस्लिमस्य ईदस्य पर्वरूपेण, कदाचित् गुरुनानक जयंती पर्वरूपेण, कदाचित् ईसाई जनानां क्रिस्मस् पर्वरूपेण अनेका पर्वाणि मन्यन्ते। एतानि सर्वा पर्वाणि जनेषु उत्साहम् आह्लादं च जनानां मनसि एकता अखण्डता च भावः उत्पन्नं कुर्वन्ति। धन्यवादः। अस्य एप्लिकेशन् नाम पायनियर् अध्यायी इति गत स्लाइड मध्ये अभवत्। एतत् एप्लिकेशन् नाम संस्कृत सुभाषितमाला। संस्कृत सुभाषितमाला इति एप्लिकेशन् धावति इत्यादि च अनेन धातुरूपाणि शब्द इति पठनार्थं भवेत्। अस्य एप्लिकेशन् नाम सहस्र संस्कृत भक्ति सॉन्ग। एतत् एप्लिकेशन् संस्कृत गाना इति श्रुत्वाम् अर्थात् भवेत्। ऐसा एप्लिकेशन नाम शब्द संग्रह तथा वाल्मीकि रामायण। ऐसा एप्लिकेशन वाल्मीकि रामायण, बालकांड, अयोध्याकांड इत्यादिना अनेन रामायणं कथा अस्ति। अस्य एतत् एप्लिकेशन नाम किदन्त शिक्षिका संस्कृत महान विचारः अस्ति। एतत् एप्लिकेशन किदन्त इति प्रत्यय संबंधित पठनार्थं भवेत्। अस्य एप्लिकेशन नाम वेदांत चैंटिंग तथा आसना। वेदांत चैंटिंग एप्लिकेशन वेदा पठनार्थं भवेत् तथा आसना योगा पठनार्थं भवेत्। एतत् चित्रं मध्ये वेदांत चैंटिंग ऑडियो एप्लिकेशन तथा सुभाषितानि एप्लिकेशन सन्ति। एतत् चित्रं मध्ये संस्कृत इंग्लिश संस्कृत ट्रांसलेटर तथा संस्कृत सुभाषित माला नाम एप्लिकेशन अस्ति। एतत् संस्कृत इंग्लिश ट्रांसलेटर नाम्ना एप्लिकेशन संस्कृत तथा हिंदी अनुवादं कर्तुं शक्नोति तथा संस्कृत सुभाषित माला इति एप्लिकेशन संस्कृत सुभाषित इति अर्थेन विद्यते। लर्न संस्कृत एप्लिकेशन इति एप्लिकेशन संस्कृत शिक्षा दीयते तथा चित्राणि मध्ये ऐसा क्रियते। एतत् चित्र नाम संस्कृत बेबी नेम्स नाम एप्लिकेशन एक एप्लिकेशन अस्ति। ऐसा एंड्रॉइड एप्लिकेशन अनेन शिशु नाम अस्ति। अन्ते वाचस्पत्य नाम एप्लिकेशन। ऐसा संस्कृत एप्लिकेशन नाम वाचस्पत्यम अस्ति। वाचस्पत्यम एप्लिकेशन संस्कृत शब्दकोश अस्ति। इति शब्दकोश सामवेद अथर्ववेद ऋग्वेद इत्यादिना अनेन वेद संग्रहीतुम् अस्ति। धन्यवाद। स्वयं अहमेव अस्मि। मम नाम त्रिकुटमनः। प्रस्तौमि। अस्माकं हि भारतदेशः अस्ति। भारतदेशः हिमालयात् कन्याकुमारी पर्यन्तं तथा अरुणाचलतः यानी प्राचीतः प्रतीचि पर्यन्तम् अर्थात् अरुणाचलतः द्वारका पर्यन्तं प्रसृतः अस्ति। हिमालयः पर्वतानां राजा कथ्यते। अतः अद्य अहं भवतां समक्षे पर्वतानां राजा हिमालयात् आरभ्य भारतस्य ये पर्यटनस्थलानि सन्ति तत्रतः अहं
पर्यटनस्थलानि विवेचनं करोमि भवतां समक्षे। प्रथमं भारतदेशे उत्तरीभागे एकः जम्मूकश्मीर इति नामकं सुन्दरं रमणीयं नामकं राज्यम् अस्ति। अत्र बहवः पर्यटनस्थलानि सन्ति। जम्मूकश्मीरः भारतस्य मुकुटमणि अपि कथ्यते। जम्मूकश्मीर मध्ये बहवः पर्यटनस्थलानि सन्ति, परञ्च तत्र कानिचित् रम्याणि पर्यटनस्थलानि सन्ति। प्रथमम् एतत् स्लैड् मध्ये अस्ति डल् सरोवरः, डल् झीलः इति नाम्ना प्रसिद्धः। अत्र अनेके पर्यटकाः आगच्छन्ति। कदा? ग्रीष्मकाले। ग्रीष्मकालात् अत्र आगच्छन्ति तथा प्रकृत्याः अनुभवम् अनुभवन्ति च। तदुपरान्तं जम्मूकश्मीर मध्ये एकः पर्यटनस्थानमपि तथा तीर्थस्थान दृष्ट्या हिन्दूनाम् एकं प्रमुखतीर्थस्थानं, तस्य नाम अस्ति बाबा अमरनाथम्। अत्र किं भवत्? अत्र भगवतः शिवेन मातः पार्वती प्रति अमरत्वं रहस्यं ददौ आसीत् पुराकाले। तथा अत्र एकं हिमस्य शिवलिङ्गम् आसीत्, यः प्राकृतिकरूपेण निर्मितः शिवलिङ्गम् अस्ति प्रतिवर्षे सर्वदा। तथा अस्य शिवलिङ्गस्य हिमस्य शिवलिङ्गस्य विशेषता का अस्ति? यदा यदा चन्द्रमाकला वर्धनं जातः तथा यदा चन्द्रमाकला अपि न्यूनं एतावत् एव अस्य लिङ्गस्य आकारं वर्धनम् एवं जातं तथा न्यूनमपि प्राप्तवान् एतत् हिमस्य लिङ्गस्य आकारं। तथा तदुपरान्ते वैष्णोदेवी एकं बहु रोचकं तीर्थस्थानम् अस्ति। एतत् चित्रम् अस्ति यस्मात् वैष्णोदेवी यात्रा प्रारम्भम् अभवत्। तत् चित्रं प्रारम्भिकद्वारः। तथा 13,000 मीटर् यावत् मार्गपर्यन्तं वयं पश्यामः एकं सुन्दरं मनमोहकं भवनं, माता वैष्णोदेवी भवनं पश्यामः वयं। तदुपरान्ते देवी दर्शनम् उपरान्ते वयं बाबा भैरवनाथ दर्शनं प्रति गच्छेत्। तदुपरान्तं वयं किञ्चित् अधः आगत्य हिमाचलप्रदेशः देवभूमिः अपि कथ्यते। देवानां यः भूमिः अस्ति स देवभूमिः अपि कथ्यते। यथा यावत् पृष्ठे वयं पश्यामः किञ्चित् हिमालयः पर्वतानां राजा अस्ति। एतावदेव शिमला पर्वतानां सम्राज्ञी, अर्थात् हिंदी भाषायाम् उक्तं शिमला पहाड़ों की रानी इति नाम्नः प्रसिद्धा अस्ति। अत्रापि बहवः पर्यटकाः ग्रीष्मकाले आगतः। हिमाचलप्रदेशे अपि बहवः देवमन्दिरः, देवीमन्दिरः तथा च ऋषीणां मन्दिरः बहूनि सन्ति। एतस्मात् कारणात् देवभूमिः अपि कथ्यते। यथा बाबा वैजनाथ महाराजस्य मन्दिरः काङ्गड़ा जनपदे अन्तर्गते। तदुपरान्तं भीमाकाली मन्दिरं सराहन। तदुपरान्तं पराशर ऋषि मन्दिरः मण्डी क्षेत्रे अस्ति। हिमाचलप्रदेशात् वयं गतवान् उत्तराखण्ड एकं पर्वतीयं राज्यं प्रति। उत्तराखण्डे अपि बहवः रम्याणि स्थलानि सन्ति, परञ्च तत्र कानिचित् रम्याणि स्थलानि सन्ति। यावत् नैनीतालमपि बहु रोचकं स्थानमस्ति। केदारनाथ अपि पर्यटकस्थानमपि अस्ति तथा तीर्थस्थानकम् अपि अस्ति। तथा पाताल भुवनेश्वर किञ्चित् दूरे गतः कुमाऊं क्षेत्रे किञ्चित् अग्रे गतः तदा पाताल भुवनेश्वर इति स्थानम् आगतः। तदुपरान्ते यत्र तया गंगा नदी उद्भवतः जातः तत् स्थानम् एतत् गंगोत्री धामः एतत् चित्रम्। तदुपरान्तं वयं किञ्चित् अधः आगत्य पंजाब प्रान्ते वीरभूमिः अपि कथ्यते। अत्र पंजाब प्रान्तस्य संस्कृतिः अपि बहु प्रसिद्धा भवति। अत्र एकं नगरम् अस्ति, तस्य नाम श्री अमृतसरं नगरम्। अमृतसर नगरमध्ये एकं स्वर्णमन्दिरम् आसीत्। अस्य निर्माणं गुरु रामदासेन द्वारा कृतवान् आसीत्। अस्य स्वर्णमन्दिरस्य परितः अमृतसर नामकं नगरं वसति अस्ति। तदुपरान्तं वयम् आगत्य अस्माकं राजधानी देहल्यां प्रति
देहली मध्ये अपि बहूनि पर्यटनस्थलानि सन्ति। प्रथमं तु अस्माकं समक्षे अस्ति लालकिलः इति नाम्ना यः प्रसिद्धः अस्ति। सः पञ्चमुगलशासकेन द्वारा निर्मितवान् तथा रक्तबन्धुप्रस्तरेण सः निर्मितम् अस्ति। तदुपरान्ते दिल्ली मध्ये कुतुबमीनारः अपि अस्ति। कुतुबमीनार उपरान्ते लोटस् टेम्पलम् इति नाम्ना यहूदीनाम् एकः मन्दिरम् अस्ति। अत्र एकस्मिन् दिने विशेषता का अस्ति, अत्र एकस्मिन् दिने वारत्रयं त्रयधर्माणि प्रार्थना अभवत् प्रतिदिने भवति। तदुपरान्तं वयम् उत्तरप्रदेशे बहूनि पर्यटनस्थलानि सन्ति, परञ्च महत्वपूर्ण पर्यटनस्थलानि मनमोहक पर्यटनस्थलानि ये सन्ति तः आग्रा मध्ये ताजमहल अस्ति। आग्रा मध्ये ताजमहल अस्ति तथा आग्रा मध्ये अनेकानि पर्यटनस्थलानि सन्ति यथा एतमादुद्दौला ताजमहल पार्श्वे अपि एकं लालकिला इति नाम्नः किला अस्ति। तथा काशी उत्तरप्रदेशे मध्ये अस्ति। काशी पर्यटकदृष्ट्या तथा तीर्थस्थलदृष्ट्या अस्माकं देशे बहु महत्त्वम् अस्ति। पर्यटनदृष्ट्या बहुदेशात् अत्र पर्यटकः आगच्छतः विदेशी आगतः तथा वयं अस्माकं संस्कृतिः पश्यामः। वाराणसी अपि एतत् चित्रमस्ति। तथा कुम्भस्य दृश्यं कुम्भं प्रति 12 वर्षपर्यन्तं कुम्भस्य योजनं भवति इलाहाबाद मध्ये। तदुपरान्ते वयम् आगतः अस्माकं प्रदेशे बिहारप्रदेशे मध्ये नालन्दा इति नाम्ना पुराः विश्वविद्यालयः अस्ति। एषः विश्वविद्यालयः न तु केवलं भारते अपि तु सम्पूर्ण विश्वे अपि बहु प्रसिद्धः आसीत् पुराकाले। एतत् चित्रमपि नालन्दा। एतत् चित्रमपि उत्तराखण्डे गङ्गानदीतीरे हरिद्वारस्य। तथा बिहारनगरे बौद्धगया नामकम् एकं स्थानम् अस्ति यत्र बुद्धस्य निर्वाणं प्राप्तवान्। बौद्धगया मध्ये बुद्धमन्दिरः अस्ति। तत्र अनेकानि बौद्धभिक्षूणि आगत्य बुद्धस्य समीपम् उपविश्य चरणारविन्दस्य समीपम् उपविश्य अवधानं करोति। तथा विष्णुमन्दिरं तत्रापि स्यात् गया मध्ये अत्र विष्णुपादस्य उपरि एतत् मन्दिरं निर्माणं जातम्। तदुपरान्ते मुङ्गेर नामकं नगरं मध्ये सीताकुण्डम् अस्ति। अस्य धर्मशास्त्र अनुसारेण अस्य प्रसिद्धिः अस्ति कि यदा माता सीता अग्निपरीक्षां दत्तवती तदुपरान्तम् अत्र आगत्य स्नानं कृतवती उष्णजलकुण्डे सीताकुण्डे अपि। नालन्दायाम् एतत् चित्रं। तथा राजस्थान मध्ये अपि अस्ति हवामहल अस्ति। एतदपि पर्यटनदृष्ट्या बहु रम्याणि रोचकानि स्थलानि मनमोहकं च अस्ति। तथा लेक पैलेस् अपि राजस्थान मध्ये अस्ति। तदुपरान्ते द्वारिका गुजरात मध्ये अस्ति यः समुद्रतीरे प्रतिवस्ति। तथा खजुराहो मध्यप्रदेश मध्ये स्थापत्यकला मनमोहकं मन्दिरं यः अस्ति सः खजुराहो अस्ति। तथा जगन्नाथपुरी वयं उड़ीसा मध्ये जगन्नाथपुरीतः तीर्थस्थलम् अपि अस्ति। तथा अनेके पर्यटकाः अत्र आगतः। जगन्नाथपुरीतः किञ्चित् किलोमीटर दूरीपर्यन्तम् अर्थात् 35 किलोमीटर पर्यन्तं कोणार्क सूर्यमन्दिरम् आसीत्, भव्य सूर्यमन्दिरम् आसीत्। तथा तमिळ्नाडु मध्ये मदुरै नामकं स्थाने नगरे एकं भव्यं मन्दिरम् आसीत्। तस्य नाम मीनाक्षीदेवी मन्दिरं। मीनाक्षीदेवी मन्दिरस्य स्थापत्यकला मनमोहकं तथा रात्रिकालस्य अस्य दर्शनं मनमोहकं च अस्ति। तथा तमिळ्नाडु प्रान्ते अपि एकं कन्याकुमारी मन्दिरम् आसीत्। सः आसमुद्रमध्ये सः एतत् मन्दिरम् अस्ति। अत्र अस्य स्थानस्य विशेषता यः अस्ति अत्र त्रयसागरस्य संगमः अस्ति। बंगाल की खाड़ी, अरब सागर तथा हिंद महासागरस्य संगमः अत्र कन्याकुमारिका मध्ये अस्ति। अस्मात् स्थानात् प्रातःकालिकः सूर्य उदयः तथा सायंकालिकः सूर्योदयः दर्शनम् अस्ति। सः मनमोहकं रमणीयं च भवति।
तथा असम मध्ये कामाख्यामन्दिरः तन्त्रविषय बहु प्रसिद्धः अस्ति। तथा दक्षिणेश्वर काली गंगासागर इति कोलकाता मध्ये अस्ति। फेरीघाट एतत् चित्रं फेरीघाट गंगासागरस्य। तथा अन्तिमे वयं गत्वा शीतप्रदेशे दार्जिलिंग मध्ये दार्जिलिंग बहु रम्याणि रोचकं पर्यटन स्थलम् अस्ति। अत्र प्रकृत्याः अस्य प्रदेशः प्रकृत्या बहु सुसज्जीकृतः अस्ति। तथा दार्जिलिंग मध्ये विभिन्नेषु देशेषु पर्यटकाः आगतः प्रकृत्या अनुभवन्ति। एतत् मम विषयम् अस्ति। भवतां समक्षे प्रस्तौमि अहम् एतत् मम विषयः। भारतीय पर्यटनस्थलानि सन्ति ये सन्ति अहं भवतां समक्षे प्रकटीकुर्वन्। तथा अधुना अतिथि वक्तव्यम्। अस्माकम् अत्र आगत्य अतिथि स्वस्य आशीर्वचनः अमृतरहस्यरूप आशीर्वचनः अस्माकं प्रति ददातु। धन्यवादः। I'll speak from here and I'll speak in English. My limitation. I am very happy and this is how you make our day. This is the best time of my day I have spent today. When you see students growing and learning and becoming knowledgeable. 3 months is a very short time. I remember you receiving there on the orientation day and it looks as if it was just yesterday. So this does not happen automatically. It happens when you have got a passion, when you work hard, and fortunately you have got an excellent guide like Dr. Bipin Jha. It is very difficult to get a person of his knowledge at this age. And we are very fortunate, you are very fortunate that he has spent 3 months with you very sincerely. That all these things are to be learned from the teacher. Not only the knowledge, but his sincerity every day. That in the entire day he takes 3, 4, 5 classes in regular courses. And after that, devoting his time here for 2 hours thrice a week. And all of you for coming, sparing time and coming here regularly. I am so happy that all of you made it at the end. And language is the basic tool we have. And everything that we learn in life is reflected through our language. You may know a lot of things, but unless you can express them clearly or write them clearly, you are no good. Our only method of communication is a language. And Sanskrit, as you know, is the mother of all languages. So you are very fortunate. Thank you very much for working so hard. Keep doing it every day. This is just the beginning, right? And now you know that so much can be done in 3 months. If so much can be done in 3 months, you can imagine your own potential, how much you have. Don't stop here. Look for other courses. Look for distance communication courses, distance mode. Do your BA, MA, PhD. There is no limit in education. And there is no age in education. And the resources are not also very much. It is only the hard work and your determination that counts. So please work very hard. I am very pleased. And 3 cheers for you and 3 cheers for Dr. Bipin Jha. Very good. प्रस्तुतिकरण है वो अवर्णनीय और अतुलनीय। और मैं आशा करूंगी कि अपने जीवन में जोश को भर के रखिएगा, ऊर्जा को बनाए रखिएगा, ताकि संपूर्ण जीवन में ये आपको कामयाब होने में सहायता करें। आप सभी लोगों की शुक्रिया।
और आशीर्वाद। Thank you very much. Some pictures in your camera. Take. आ जाओ। I didn't bring. Manish, you have camera. Phone, no? He doesn't. Phone. Phone. Yeah, take some, no? Yeah. Okay. आ जाओ। आइए बैठिए कुछ आप अपना वेरी गुड। आप यहाँ। आप अपना दे दीजिए। हाँ, Okay. take 2, 3. Yeah. Already. Taken ना? Yes, sir. Thank you. Already. अच्छा, मैंने लिया नहीं। भाई मैं ले लेता हूँ आपके लिए। लाइए। ऐसे। मुझे बटन बताइए। बटन। हाँ। मुझे बताइए कौन सा बटन है? ये ना, इसको क्लिक करेंगे तो आ जाएगा। हाँ। ये तो रिकॉर्डिंग पे लगा हुआ है। नहीं कोई दिक्कत नहीं। अच्छा, कोई दिक्कत। रिकॉर्डिंग के समय जाएगा। ओके यार। सर आप भी आइए। यस विपिन जी, यू शुड बी हियर। आई नहीं कम मैं आपके में ले लेता हूँ, मुझे इसमें समझ में नहीं आ रहा है। कुछ नहीं आ रहा था, कोई आप बात वो नहीं। ले लीजिए ना अभिषेक, ये ले हाँ लाइए, मुझे दीजिए। अरे मैं क्या करूँगा, यहाँ रख रहा हूँ। ठीक है। यहाँ पे